नमः श्री यते राजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने तापहारिणे श्री गुरुभ्यो नमः हरिः ओम। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। नमः श्री शंकरानन्द गुरुपादाम्बुजन्मने सविलास महामोह ग्राह ग्रासैक कर्मणे। किमपि प्रष्टव्यमस्ति वा? अग्रे गच्छामि। अन्तिमे पृच्छामः। अन्ते हा अस्तु। पूर्वस्मिन् पाठे एतावान् विषयः जातः, मृण्मयः धीमयः इति घटः द्विविधः। सर्वेपि पदार्थाः स्वस्वरूपेण ईश्वरेण सृष्टाः, तेषु भोग्यत्वं जीवेन सृष्टम् इति पूर्वम् उपवादितम्। अनयोर्मध्ये अर्थात् वस्तुस्वरूपस्य तत्र जीवसृष्टस्य भोग्यत्वस्य च मध्ये कः बन्धकृत्, बन्धं कः जनयति, सुखं दुःखं वा कः जनयति इति चेत् धीमयः बन्धकृत् अन्वयव्यतिरेकाभ्यां धीमयो जीवबन्धकृत्, धीमयः मनोमयः स एव जीवस्य बन्धस्य हेतुः। कथमिदं निश्चीयते? अन्वयव्यतिरेकाभ्यां धीमयस्य मनोमयस्य सत्त्वे बन्धः, मनोमयस्य अभावे बन्धाभावः इति तत्सत्त्वे तत्सत्त्वं तदभावे तदभावः इति यौ अन्वयौ व्यतिरेकौ प्रसिद्धौ ताभ्यां धीमयस्य सत्त्वे एव यस्मात् बन्धो जायते तस्मात् तदेव बन्धस्य हेतुः। सत्यस्मिन् सुखदुःखे स्तः अस्मिन् सति, सुखदुःखे स्तः अस्मिन् धीमये सति, तस्मिन् असति न द्वयं, तस्मिन् असति धीमयस्य अभावे न द्वयं, द्वयमपि नास्ति अर्थात् सुखं दुःखं वा नास्ति इति पूर्वमुक्तं, तस्य विवरणं करोति अग्रे। ननु उक्तौ अन्वयौ व्यतिरेकं बाह्यार्थविषयौ किं न स्याताम् इत्यत आह। एवं शङ्का, धीमयस्य सत्त्वे बन्धः तदभावे तदभावः इत्येव किमर्थम्? वस्तुस्वरूपस्य सत्त्वे एव बन्धः तदभावे तदभावः इत्येव कुतो न स्यात् इति चेत् तत्र प्रमाणं वदति, असत्यपि च बाह्यर्थे स्वप्नादौ बाध्यते नरः, समाधिसुप्तिमूर्च्छासु सत्यप्यस्मिन् न बध्यते। बाह्यः अर्थः बन्धस्य हेतुः न भवति। कुतः न भवति इति चेत् असत्यपि च बाह्यार्थे, बाह्यार्थे असत्यपि, बाह्यार्थः बाह्यः विषयः नास्ति चेदपि स्वप्नादौ बध्यते नरः। स्वप्नः प्रसिद्धः, यथा जाग्रद्दशायाम् अस्माकं सुखं दुःखं वा भवति केनचित् हेतुना, तद्वदेव स्वप्नेऽपि सुखं दुःखञ्च भवति। इदम् अनुभवसिद्धं, तत्रापि यत्किञ्चित् निमित्तं भवति, सुखं दुःखञ्च जायते। किन्तु कः भेदः? जाग्रद्दशायां सुखदुःखकारणतया
बाह्यः पदार्थः अस्ति, किन्तु स्वप्ने बाह्यः पदार्थः नास्ति। जाग्रत्काले सुखं दुःखं जायते चेदपि तत्र निश्चेतुं न शक्यते अत्र सुखदुःखयोः कारणं किं, बाह्यः पदार्थो वा उत मनोमयः इति निश्चेतुं न शक्यते, यतः उभयमस्ति। बाह्यः पदार्थोऽपि अस्ति एवमेव मनोमयः पदार्थोऽपि अस्ति, यथा पूर्वं मणिविषये उक्तं, तत्र मणिरपि वर्तते, अनन्तरं केनचित् प्राप्तं प्राप्तत्वम् अस्ति, अन्यस्य अप्राप्तत्वम् अस्ति इत्येवं तत्तन्मनोकृतम् अपि रूपं वर्तते, स्वरूपमपि वर्तते। स्वप्ने तु एवं नास्ति, तत्र बाह्यविषयः कोऽपि न भवति। उदाहरणार्थम् अन्यदुदाहरणं वदामि, जाग्रत्काले भयं जातं कुतः, सर्पस्य कारणात्, सर्पः आसीत् अतः भयं जातं। स्वप्ने स्वप्नेपि भयं जातं, तत्र बाह्यः सर्पः नास्ति तथापि भयं जातं, कुतः, तत्र मनोमयः कश्चन सर्पः आसीत्, मनोमयः सः। जाग्रत्काले भयम् अथवा क्रोधः आसीत्, कश्चन शत्रुः समीपमेव आगतः, तथा च बहिः शत्रोः सत्त्वात् तत्र भयं जातं, क्रोधो वा जातः, किन्तु तत्र बाह्यः शत्रुः वर्तते, स एव बुद्धौ प्रविष्टः शत्रुत्वेन, सः अनेन दृष्टः, अतः शत्रुत्वविशिष्टः, शत्रुत्वाकारेण अपि तस्य सत्त्वात्, शत्रुत्वाकारः मनोमयः, तर्हि शत्रुत्वाकारप्राप्तिः मनोमयः, मनोमयः शत्रुः क्रोधं प्रति कारणं वा अथवा बाह्यः विद्यमानः शत्रुर्वा। अत्र न निश्चीयते चेदपि स्वप्नेऽपि खलु एवमेव जायते, तत्रापि पुनः क्रोधः अथवा भयं जायते, तत्र तु बाह्यार्थः नास्ति। एवञ्च स्वप्ने इदं वयं स्फुटं ज्ञातुं शक्नुमः, बाह्यस्य वस्तुनः अभावेऽपि सुखं दुःखं वा जायते, तथा च किं स्यात्, तत्सत्त्वे तत्सत्त्वम् इति अन्वयसहचरः, तदभावे तदभावः इति व्यतिरेकसहचरः इत्युच्यते। तत्र एतद्विपरीततया अन्वयसहचरस्थाने अन्वयव्यभिचारः अस्ति अथवा व्यतिरेकव्यभिचारः अस्ति, तदा कार्यकारणभावः न सिद्ध्यति। तदभावेऽपि तत्सत्त्वम्, यथा स्वप्ने बाह्यः पदार्थः नास्ति सुखं दुःखं वा अस्ति, तथा च तदभावेऽपि तत्सत्त्वम्, अर्थात् अन्वयविचारः कारणत्वेन अभिमतं यत् तस्य बाह्यस्य अभावेऽपि सुखं दुःखं वा कार्यं जातम्। यदि बाह्यपदार्थ एव सुखदुःखे प्रति कारणं स्यात्, तर्हि स्वप्ने बाह्यपदार्थस्य अभावात् सुखं दुःखं वा वस्तुगत्या न भवेत् किन्तु भवति, तेन ज्ञायते बाह्यं वस्तु न सुखदुःखकारणम्। तदुच्यते असत्यपि च बाह्यर्थे स्वप्नादौ बध्यते नरः, बाह्यस्य अर्थस्य अभावेऽपि स्वप्नादौ बन्धः सुखं दुःखं वा जायते, तथैव व्यतिरेकौ विचारः इति इदानीम् उक्तः। अन्वयव्यभिचारोऽपि उच्यते, अन्वयविचारो नाम इदानीं कारणम् अस्ति तथापि कार्यं न जायते, एवं कुत्र भवति, समाधिसुप्तिमूर्च्छासु, कश्चन योगी समाधिदशायां वर्तते अथवा कश्चन सुषुप्तः पुरुषः वर्तते अथवा कश्चन मूर्च्छाङ्गता मूर्छितः पुरुषः अस्ति, अत्र एतासु तिसृषु अवस्थासु बाह्यः अर्थः वर्तते, योगी समाधिं गतश्चेदपि परितः वस्तूनि सन्ति, तत्र शत्रवः भवेयुः, मित्राणि भवेयुः अथवा पशवः, कीटाः, ये केचन भवेयुः, ते सर्वे बाह्याः पदार्थाः सन्ति चेदपि समाधिदशायां स्थितस्य अस्य योगिनः न किमपि दुःखं न वा सुखं,
तेन किं ज्ञायते बाह्यस्य सत्त्वेपि यस्मात् सुखं दुःखं वा न जातं तस्मात् बाह्यपदार्थः सुखं दुःखं प्रति वा न कारणम् एवं सुषुप्तावपि तथैव सुषुप्तावपि यः सुषुप्तिं गतः पुरुषः तत्र समीपे अन्यद् यत्किञ्चित् वस्तु भवेत् नाम यत्किञ्चिदपि भवितुमर्हति कदाचित् सुषुप्तपुरुषस्य समीपे एकः सर्पः आगतः स्यात् तथापि तस्य भयं न जायते यदि बाह्यः अर्थ एव सुखदुःखजनकः तर्हि सुषुप्तौ अपि सुखं दुःखं वा स्यात् तदपि नास्ति एवं मूर्छावस्थायामपि बाह्ये अर्थे सत्यपि सुखं दुःखं वा न जायते एतेन किं ज्ञायते बाह्यः पदार्थः सुखं दुःखं प्रति वा न कारणम् अन्वय वितरेकाभ्यां मनोमयस्य हेतुत्वं पूर्वमुक्तम् इदानीम् अन्वयविभिचारात् वितरेकविभिचाराच्च बाह्यस्य पदार्थस्य कारणत्वं नास्ति बन्धहेतुत्वं नास्ति इत्युच्यते उक्तरीत्या तदभावेपि तत्सत्त्वं बाह्यपदार्थस्य अभावेपि सुखदुःखसत्त्वम् अनन्तरं तत्सत्त्वेपि तदभावः बाह्यपदार्थस्य सत्त्वेपि सुखदुःखाभावः तस्मात् बाह्यपदार्थः बन्धं प्रति न कारणम् व्याख्याने नरः अर्थात् मनुष्यः एतदुपलक्षणमन्येषामपि नरः इत्युक्तौ न केवलं नरः नारी वा भवतु अन्ये वा जीवाः उपलक्षणतया सर्वे जीवाः ग्राह्याः अन्येषामपि स्वप्नादौ स्व आदिशब्दा वर्तते तत्र स्वप्नस्मृत्यादिकाले स्मृतिकालेपि बाह्यः विषयः न भवति इत्युक्तं बाह्यार्थे अनुकूले योषिदादौ प्रतिकूले व्याघ्रादौ च पारमार्थिकविषये असत्यपि स्वप्नकाले अनुकूलतया योषित् नास्ति प्रतिकूलतया व्याघ्रोऽपि नास्ति तथा पारमार्थिकस्य व्याघ्रस्य योषितः वा अभावेपि असत्यपि अविद्यमानेपि बध्यते बध्यते नाम सुखदुःखाभ्यां विद्यते सुखं दुःखं वा प्राप्नोति समाध्यादिषु तु अस्मिन् बाह्यार्थे सत्यपि न बध्यते न सुखदुःखादिभा भवति इदानीम् उक्तमिति अतः तद्विषयौ अन्वयौ वितरेकौ न स्तः तत्सत्त्वे तत्सम्मिति इति अन्वय वितरेकसहचरौ न स्तः बाह्यार्थविषये पुनश्शङ्कते मनोमयप्रपञ्चस्य बन्धतत्त्वेन अन्वयवितरेकौ उदाहरणेन स्पष्टयति इदानीं पूर्वोक्तस्य अर्थस्यैव विस्तरः क्रियते पूर्वं किमुक्तं मनोमयं वस्तु अथवा मनोमयः प्रपञ्चः बन्धहेतुः इति तद्दर्शयति दूरदेशं गते पुत्रे जीवत्ये वात्र तत्पिता विप्रलम्भकवाक्येन मृतं मत्वा प्ररोदिति कस्यचन पुत्रः दूरदेशं गतः दूरदेशं गत्वा तत्र केनापि कारणेन गतः कमपि उद्योगं प्राप्तवान् कार्यं स्वकार्यं कुर्वन् अस्ति सुखेन अस्ति एतत् सुखेन पुत्रः जीवति अस्य पुत्रः किन्तु दूरदेशं गते पुत्रे जीवति सति सप्तमी दूरदेशं गते पुत्रे जीवति सति जीवति सत्येव अत्र तत्पिता किं जातं पितुः इति चेत् विप्रलम्भकवाक्येन किं जातम् एनं वञ्चयितुं कश्चित् किमुक्तवान् भवतः पुत्रः मृतः तत्र कोऽपि अपघातः जातः अथवा भूकम्पनं जातं वृष्टिः जातिवृष्टिः जाता एवञ्च यत्किञ्चित् कारणम् उक्त्वा तत्र बहवः मृताः भवतः पुत्रोऽपि मृतः इति वक्तुं मम दुःखं जायते इति वदति वस्तुगत्या सः वञ्चकः मिथ्या वदति पुत्रस्तु जीवन्नेव अस्ति तथापि एवं रीत्या विप्रलम्भकवाक्येन विप्रलम्भः प्रतारणः किञ्च प्रतारणाय मिथ्यावाक्यं तत्तेन प्रयुक्तं तेन मृतं मत्वा प्ररोदिति
इदानीं तस्य वचनं श्रुत्वा सा सत्यमेव वदति इति चिन्तयन् अस्य पितुः महद्दुःखं जातं। कुतुः कुतः जातं? यतः पुत्रः मृतः खलु। एकाकी पुत्रः अत्यन्तम् उत्तमः, अत्यन्तं मयि प्रीतिमान्, ममापि तथैव तस्मिन् प्रीति, सर्वदा तं स्मरामि, सर्वदा स्मरामि। तर्हि एवंविधः पुत्रः मृतश्चेत् अहमेव मृतः, तादृशं दुःखम् अनुभवति। वस्तुगत्या किं वर्तते? बाह्यार्थः कथमस्ति? बाह्यार्थः पुत्रः, बाह्यार्थं बाह्यार्थः जीवन् पुत्रः, पुत्रः जीवन् अस्ति। बाह्यार्थः जीवन् पुत्रः। तर्हि मनोमयः कः अत्र? मनोमयः पुत्रः कः? मृतः। मनसा कल्पितः, मृतत्वेन मनसा कल्पितः पुत्रः सः मनोमयः पुत्रः। वस्तुतः मरणं नास्ति, जीवत्येव पुत्रः, किन्तु अत्र विपरीतं जातं। बाह्यार्थस्य जीवतः पुत्रस्य सद्भावेपि केवलं मनोमयेन मृतेन पुत्रेण अयं दुःखम् अनुभवति। अनेन दृष्टान्तेनापि ज्ञायते यत् मनोमय एव बन्धयति। देशान्तरं प्राप्ते पुत्रे तत्र जीवत्येव सति, अत्र सुगृहे स्थितः तस्य पिता विप्रलम्भकस्य मिथ्यावचनैः परवञ्चकस्य मिथ्यावचनं त्वत्पुत्रो मृतः इत्येवं रूपेण वाक्येन स्वपुत्रं मृतं कल्पयित्वा प्ररोदिति प्रकर्षेण रोदनं करोति इति व्याख्यानम्। अनन्तरं मृतेऽपि तस्मिन् वार्तायाम् अश्रुतायां न रोदिति, अतः सर्वस्य जीवस्य बन्धकं मानसं जगत्। प्रागुक्तविपरीततया कदाचित् किं जातं? देशान्तरं गतः पुत्रः केनापि कारणेन तत्र मृतः, किन्तु अत्र स्वगृहे विद्यमानः तस्य पिता इदं नैव ज्ञातवान्। एवं जातं, काचित् दुर्घटना जाता, मम पुत्रः तत्र मृतः इति अयं नैव जानाति। तेन सह किं मन्यते? यथा पूर्वं मम पुत्रः तत्र सुखेन जीवति इति सन्तोषेणैव वर्तते। ये अन्ये इमं विषयं ज्ञात्वा, अरे तस्य पुत्रः मृतः वर्तते, अयं तु एवं रीत्या अत्र मन्दहासं कुर्वन् सुखेन अस्ति इति चिन्तयेत्, किन्तु किं जातं तत्र? पुत्रः मृतः इत्येव अयं न जानाति। तथा च अत्र किं जातं? बाह्यः पदार्थः मृतः पुत्रः। बाह्यः पदार्थः बन्धहेतुश्चेत् तर्हि बाह्यः पदार्थः मृतः पुत्रः अस्य दुःखं जनयेत्, किन्तु अयं तु सुखम् अनुभवति। कुतः? तत्र मनोमयः पदार्थः, मनोमयं वस्तु वर्तते जीवन् पुत्रः, अतः पुत्रः जीवतीति मनोमयेन जीवता पुत्रेण अयं सन्तोषम् अनुभवति। मृतेऽपि तस्मिन् वार्तायाम् अश्रुतायां, पुत्रमरणस्य वार्ता यावन्न श्रुता तावत् न रोदिति, रोदं न करोति। अनेन किं ज्ञायते? अतः सर्वस्य जीवस्य बन्धकृन् मानसं जगत्। सर्वस्यापि एवमेव, सर्वस्यापि जीवस्य मानसं जगदेव बन्धकृत् बन्धं करोति। बहिरर्थः यथा कथञ्चिद्वा भवतु, अयं मनसा यथा यथा तं पदार्थं कल्पयति तथा तथा सुखं दुःखं वा अनुभवति। तस्मिन्नेव पुत्रे तत्रैव मृतेऽपि तन्मृतिवार्तायाम् अश्रुतायां सत्यां न रोदति, न रोदनं करोति। फलितमाह एवञ्च बाह्यपदार्थस्य सुखदुःखहेतुत्वं विविचरितमिति पूर्वं दर्शितम्। अत्र तु अन्वयव्यतिरेकौ मनोमयपदार्थस्य स्तः इति दर्शितं। तेन इदं सिद्धं भवति यत् अतः सर्वस्य जीवस्य मानसं जगदेव बन्धकृत् सुखदुःखकारणम्। अग्रे धीमयस्यैव जगतः बन्धहेतुत्वाङ्गीकारे बाह्यार्थ अपलापात् अपसिद्धान्तापातस्य
इति शक्यते एवमस्ति शङ्का क्रियते यथा सिद्धान्तिना किमुक्तं धीमयं वस्तु बन्धहेतु न वाक्यार्था एवञ्च अपसिद्धान्तः अपसिद्धान्तो नाम कः सिद्धान्तरीत्या बाह्यः पदार्थः वर्तते केवलं बौद्धानां मध्ये ये योगाचाराः इति सन्ति ते वदन्ति बाह्यः पदार्थः कोऽपि नास्ति आन्तरं क्षणिकविज्ञानमेव बहिः भासते नास्ति बाह्यार्थः इति सः तेषां सिद्धान्तः अस्माकं तु न तथा एवं सति उक्तरीत्या मनोमयस्य बन्धहेतुत्वम् इति उच्यते तर्हि अस्माभिः नाम सिद्धान्तिभिः स्वसिद्धान्तविरुद्धम् उक्तं स्यात् इति शङ्का श्लोकः विज्ञानवादो बाह्यार्थवैयर्थ्यात् स्यात् इहेति चेत् न हृद्याकारमाधातुं बाह्यस्यापेक्षितत्वतः एवं शङ्का विज्ञानवादः बाह्यार्थवैयर्थ्यात् स्यात् बाह्यार्थाणां वैयर्थ्यात् विज्ञानवादस्यात् इह विज्ञानवादस्यात् इति चेत् इति शङ्का पूर्वं सिद्धान्तिना उक्तरीत्या बाह्यार्थः सुखदुःखजनने व्यर्थः मानसं वस्तु एव सुखं दुःखं वा जनयति तर्हि बाह्यार्थः व्यर्थः बाह्यार्थव्यर्थश्च निर्वाहः सुखदुःखनिर्वाहः सर्वोऽपि आन्तरेण पदार्थेन विज्ञानेन अतः विज्ञानमनोवृत्तिः तेनैव निर्वाहो भवति बाह्यः पदार्थः नापेक्षितः तर्हि यथा ते क्षणिकविज्ञानवादिनः बौद्धाः योगाचाराः बाह्यार्थं निराकुर्वन्ति तद्वत् इदानीं सिद्धान्तिनापि तेषां मार्गः अनुसृतः स्यात् विज्ञानवादः बाह्यार्थवै वैयर्थ्यात् स्यात् इह इति चेत् तदा उच्यते व्याख्याने यद्यपि मानसप्रपञ्चस्यैव बन्धहेतुत्वं तथापि तद्धेतुत्वेन बाह्यार्थस्यापि स्वीकारात् न विज्ञानवादप्रसङ्ग इति भावः अयमर्थः विज्ञानवादः नापतति यतः मनोमयस्य कारणत्व अङ्गीकारेऽपि बाह्यार्थः नास्ति इति न वयं वदामः वयं बाह्यार्थो नास्ति इति न वदामः वयं किं वदन्तः स्मः बाह्यार्थः बन्धहेतुर्नास्ति इत्येव वदामः तावता न बाह्यार्थं निराकुर्मः मनोमयः पदार्थः अस्ति स एव बन्धहेतुः किन्तु मनोमयस्य पदार्थस्य उत्पत्तये बाह्यार्थः अवश्यं कारणं भवति बाह्यार्थस्य अभावे मनोमयस्य उत्पत्तिरेव न भवति अतः मनोमयपदार्थो नाम कः मनसा कल्पितः पदार्थः मनसा कल्पयितुं ततः प्राक् तादृशः बाह्यार्थः पूर्वं स्यात् अत एव तत्सदृशः मनोमयः पदार्थः उत्पन्नः यथा प्रतिबिम्बः जायते इत्येतावता बिम्बं विना प्रतिबिम्बो न जायते तद्वत् बाह्यार्थस्य बन्धहेतुत्वाभावेऽपि योऽयं बन्धहेतुः मानसपदार्थः अस्य हेतुतया तद्वर्तते बाह्यार्थस्य अभावे मनोमयस्य पदार्थस्यापि उत्पत्तिर्भवितुम् अर्हति तदुच्यते व्याख्याने यद्यपि मानसप्रपञ्चस्यैव बन्धहेतुत्वं तथापि तद्धेतुत्वेन मानसप्रपञ्चहेतुत्वेन बाह्यार्थस्यापि स्वीकारा बाह्यार्थः अस्माभिः स्वीक्रियत एव न निराकुर्मः निराकरणे सति विज्ञानवादः आयाति तथा तु नास्ति न हृद्याकारमाधातुं बाह्यस्यापेक्षितत्वतः न इति प्रागुक्तमतस्य निराकरणं तत्र किमुच्यते न हृद्याकारमाधातुं हृदिभवं हृद्यं मनोमयम् इत्यर्थः मनोमयस्य आकारस्य आधातुं
मनोमयस्य आकारस्य प्राप्तये बाह्यस्य अपेक्षितत्वात् बाह्य पदार्थ अपेक्षते यथा न्यायशास्त्रे उच्यते कश्चन कुलालः घटं करोति चेत् तं घटं प्रति सः कुलालः कारणं तस्य कुलालस्य पिता कारणं न वा इति पृष्टे सति अन्यथा सिद्धः सः इत्युच्यते कुलालस्य पिता इमं घटं प्रति न कारणं तावता तत्र कुलालस्य पिता नास्ति इति नास्ति कुलालस्य कश्चन पिता भवेदेव तर्हि कुलालपितुः निराकरणं न क्रियते किं निराक्रियते तस्य कुलालपितुः इमं घटं प्रति कारणत्वं निराक्रियते तद्वत् बाह्यार्थस्य बन्धहेतुत्वं निराक्रियते अस्माभिः न तु बाह्यार्थ एव निराक्रियते अनन्तरम् अग्रे गत्वा वदति ननु न हृद्याकारसमर्पणाय बाह्यपदार्थः अपेक्षणीयः पूर्वपूर्वमानसप्रपञ्चसंस्कारस्यैव उत्तरोत्तरमानसप्रपञ्चहेतुत्वोपपत्तेः इत्याशङ्क्य प्रौढवादिना तदङ्गीकरोति अर्थात् एवं शङ्का क्रियते हृद्याकारसमर्पणाय मनोमयस्य पदार्थस्य उत्पत्तये बाह्यपदार्थः अपेक्षणीयः इति भवद्भिरुक्तं तन्न सङ्गच्छते यतः अयं मानसपदार्थः कथम् उत्पन्नः पूर्वं कश्चन बाह्यः पदार्थः आसीत् एतत् सदृशः तेन इदम् उत्पन्नम् इति न अत्र शङ्काकर्ता वदति अस्य मानसपदार्थस्य कारणमपि पूर्वं विद्यमानः कश्चन मानसपदार्थः एव एवञ्च अत्र किं जातं मानसप्रपञ्चः स्व उत्पत्तये बाह्यपदार्थं बाह्यप्रपञ्चमपेक्षते इति नास्ति नियमः एवञ्च बाह्यपदार्थः निराक्रियतान्नाम् बाह्यपदार्थो नास्ति सर्वं मानसमेव वर्तते मनसा एव कल्पितं सर्वम् इति वक्तुं खलु शक्यते किमर्थं बाह्यपदार्थः इति पूर्वपूर्वमानसप्रपञ्चसंस्कारस्यैव पूर्वं कश्चन मानसपदार्थः अनुभूतः यथा पूर्वम् अनेकानि उदाहरणानि उक्तानि इदानीं सर्पं दृष्ट्वा भीतिर्जायते सर्पः भीतिहेतुः जाग्रदशायां सर्पः अस्ति अतः भयं जातं स्वप्नेपि तथैव सर्पं दृष्ट्वा भयं जातं किन्तु तत्र कथं भयं जायते सर्पस्य अभावेपि सर्प अनुभवजन्यः संस्कारः वर्तते सर्पानुभवजन्यसंस्कारवशात् पुनः स्वप्नकालेपि सर्पात् भीतिर्जायते तत्र पूर्वं बाह्य बहिः सर्पः आसीत् इत्यवश्यं स्वीकर्तव्यमिति नास्ति पूर्वमपि सर्पः कल्पिते एव स्यात् पूर्वं यत् दृष्टं सुखहेतुत्वेन वा दुःखहेतुत्वेन वा तत् तथैव तत्र भवेदिति न पूर्वमपि कल्पितं पूर्वं मिथ्यापदार्थविषयक अनुभवो जातः अर्थात् मानसप्रपञ्चविषयक अनुभवः जातः सः अपि मानस एव आसीत् तज्जन्यसंस्कारवशात् इदानीम् अपरः मानसपदार्थः सृज्यते इति खलु वक्तुं शक्यते इति शङ्कायां प्रौढवादेन तदङ्गीकरोति अभिपेक्ष्य तदङ्गीकरोति इत्यर्थः वस्तुगत्या यः सिद्धान्तो न भवति किन्तु अन्यस्य कस्यचित् मतस्य निराकरणाय तात्कालिकतया कश्चन अन्यः स्व अनभिमतोऽपि सिद्धान्तः उच्यते चेत् सः प्रौढवादः इत्युच्यते इदानीमपि तथैव बाह्यार्थस्य वैयर्थ्यमस्माभिर्नोच्यते इति पूर्वम् उक्तम् इदानीं समाधानान्तरं वक्तुं बाह्यार्थस्य वैयर्थ्यम् अङ्गीकरोति वैयर्थ्यमस्तु वा बाह्यं न वारयितुमीष्महे प्रयोजनमपेक्षन्ते न मानानीति स्थितिः अयमर्थः वैयर्थ्यमस्तु वा अथवा वैयर्थ्यम् अस्तु बाह्यः अर्थः व्यर्थः व्यर्थस्यार्थि खलु भवद्भिः पूर्वम् आपादितम् अङ्गीकुर्मः सत्यं बाह्यः अर्थः व्यर्थ एव
आंतरः पदार्थः मनोमयः पदार्थः एव बन्धहेतुः बाह्यः व्यर्थः इति अहम् अङ्गीकरोमि किञ्चित् वैयर्थ्यमस्तु वैयर्थ्यमस्तु वा बाह्यं न वारयितुमीष्महे तथापि वैयर्थ्याभावे वैयर्थ्यसत्त्वेपि अर्थात् प्रयोजनाभावेपि विज्ञानवादस्य प्रसक्तिस्तु न भवति बाह्यं न वारयितुम् ईष्महे विज्ञानवादे यथा बाह्यार्थस्य निराकरणं न तथा इह वयं तत् निराकुर्मः निराकर्तुं न शक्यते यतः तदस्ति अस्ति चेदपि व्यर्थं खलु इति चेत् व्यर्थं भवतु नाम व्यर्थम् इत्येतावता विद्यमानम् अविद्यमानं न भवति किं विद्यते किं न विद्यते इत्यत्र कथं निर्णयः यदस्तित्वेन अनुभूयते अस्ति इति अनुभूयते तदस्ति यन्नास्ति इत्यनुभूयते तन्नास्ति यस्य प्रयोजनं वर्तते तदस्ति यस्य प्रयोजनं नास्ति तन्नास्ति इति नास्ति निष्प्रयोजनमपि किञ्चित् भवत्येव अतः यद्विद्यते तत्सर्वं सार्थकम् इति न नियमः तस्य प्रयोजनाभावेपि तद्वस्तु प्रमाणसिद्धं चेत् तदङ्गीकरणीयम् इदानीं सुखदुःखहेतुतया बाह्यः पदार्थो नास्ति बाह्यपदार्थस्य सुखदुःखहेतुत्वं नास्ति तथापि बाह्यः पदार्थः अस्ति केवलं न वारयितुमिष्महे यतः प्रयोजनमपेक्षन्ते न मानानीतिः स्थितिः वस्तुसिद्धिः कथं भवति प्रमात्मकज्ञाने जाते अतः तत्र प्रमेयम् अस्ति तर्हि प्रमाणस्य प्रवृत्त्या प्रमा जायते तत् प्रमेयम् अस्ति इति ज्ञायते किन्तु प्रमोत्पत्तेरनन्तरम् अस्य प्रमेयस्य प्रयोजनं किम् प्रयोजनं किमपि नास्ति वा तर्हि इदं नास्ति इति भवति वा न भवति प्रमाणस्य एतावदेव कारणं प्रमाणमेव वस्तु वस्तुनः सद्भावे असद्भावे वा कारणं प्रमाणेन वस्तुसद्भावः निश्चितश्चेत् सः निष्प्रयोजनोऽपि अस्त्येव तदुच्यते प्रयोजनमपेक्षन्ते न मानानि प्रमाणानि न प्रयोजनमपेक्षन्ते इति हि स्थितिः इत्येव लोके पश्यामः यथा मार्गे गच्छामः रामः गन्तव्यः अस्ति तदानीं गमनकाले पार्श्वे विद्यमानं तृणं वा शिलां वा दृष्टवन्तः गमनस्य यद् सार्थक्यं वर्तते पुनश्च गमनस्य मार्गं पश्यामः तस्य मार्गदर्शनस्यापि प्रयोजनं वर्तते किन्तु यत्किञ्चित् तृणं वा पाषाणं वा दृष्टवन्तः तत् तृणपाषाणादिविषयकज्ञानं सार्थकं वा निरर्थकं वा निरर्थकमेव तत् यतः तस्य ज्ञानेन इदं तृणम् अथवा इयं शिला इति ज्ञानस्य किमपि प्रयोजनं नास्ति तथापि तदस्ति खलु कुतः प्रत्यक्षप्रमाणसिद्धम् अतः प्रयोजनं न अपेक्षन्ते मानानि इति स्थितिः व्याख्याने तर्हि विज्ञानवादात् को भेदः इत्यतः बाह्यं विज्ञानवादिनः बाह्यार्थमेव अपलपन्ति निराकुर्वन्ति वयं न तथा इत्ययमेव भेदः इत्यर्थः प्रयोजनशून्यत्वात् अभ्युपगमोऽपि अयुक्त एव इत्याशङ्क्याः प्रयोजनमपेक्षन्ते प्रयोजनशून्यत्वात् प्रयोजन अभावात् बाह्यार्थस्य अङ्गीकारोऽपि अयुक्तः इति शङ्कां निराकरोति प्रयोजनम् मानाधीना वस्तुसिद्धिः न प्रयोजनाधीना अन्यत्र भाष्यकाराः वदन्ति प्रत्ययाप्रत्ययौ हि सद्भाव असद्भावयोः निमित्तं न पुनरन्यार्थत्वम् अनन्यार्थत्वं वा इति अर्थः स्फुटः तत्र प्रमाणं वर्तते प्रमा जाता तर्हि वस्तुप्रमेयम् अस्ति प्रयोजनं तस्य भवतु वा मा भवतु
प्रयोजनाधीन मानसिद्धस्य प्रयोजन शून्यत्व मात्रेण असत्वस्य लौकिकैर्वादिभिर्वा अनभ्युपगमः। लौकिकः वैदिकः वा एकेचन प्रयोजन शून्यं जगति तले नास्ति इति वक्तुं शक्नोति। अग्रे बंधस्ते मानसद्वैतं तद्विरोधेन शाम्यति अभ्यसे योगमेव अतः ब्रह्मज्ञानेन किं वद एवं शङ्कते। मानसद्वैतस्यैव बन्धहेतुत्वे तस्य मनोनिरोधात्मक योगेनैव निवृत्ति सम्भवा ब्रह्मज्ञानस्य बन्धनिवर्तकत्वाभ्युपगमो विरुद्धेन इति शङ्कते। बन्धश्चेति मनोमयं वस्तु बन्धहेतुः अतः बन्धः निवर्तनीयश्चे बन्धहेतुः न स्यात्। बन्धहेतुः निवर्तते तर्हि बन्धो निवर्तते। बन्धहेतुः कः? मनोमयं वस्तु। अस्य निवृत्तिः तर्हि कथं स्यात्? मनोमयस्य वस्तुनः निवृत्तिः कथं स्यात् इति चेत् मनः कार्यं करोति चेत् मनोवृत्तिर्जायते चेदेव खलु मनोमयस्य उत्पत्तिः। यदि मनः निगृहीतं योगिनः मनः निगृहीतं चेत् तर्हि मनोवृत्तिर्न जायते, तेन मनोमयस्य वस्तुनः उत्पत्तिर्नास्ति। तथा च योगेन मनोमयप्रपञ्चस्य निवृत्तौ अवश्यं सुखं दुःखं वा निवर्तते। तर्हि बन्धनिवृत्त्यर्थं ज्ञानं किमर्थम् अपेक्षितम्? सुखस्य दुःखस्य वा प्राप्तिर्बन्धः? बन्धहेतुश्च मनोमयं वस्तु, तत्र मनः योगेन निरुद्धं निगृहीतं, तेन सुखं दुःखं वा न जायते। तथा च अन्यत्र उच्यते खलु तद्धेतोरेव तद्धेतुत्वे मध्ये किं तेन योगेनैव मनसः निग्रहः तेन सुखदुःखनिवृत्तिः भवति चेत् किं ज्ञानेन इति शङ्का। बन्धश्चेन्मानसद्वैतं तद्धिरोधेन शाम्यति मानसद्वैतं बन्धश्चे अर्थात् जीवसृष्टं मानसद्वैतं बन्धस्य कारणं चेत् तर्हि तद्धीरोधेन शान्ति रोधः निरोधः। तद्धि नाम मनोवृत्तिः, मनोवृत्तिनिरोधेन अर्थात् मनसः निरोधः, तेन मनोवृत्तेरनुदयः, तेन बन्धस्य शमनम्। तर्हि अभ्यसेद्योगमेव अतः तर्हि योगस्य अभ्यासेनैव इदं सिद्ध्यति। ब्रह्मज्ञानेन किं वद, ब्रह्मज्ञानेन किं भवेत्? यदस्माभिः साधनीयमासीत्, यन्निवर्तनीयमासीत् दुःखं, तदिदानीं योगेन निवृत्तं किं ज्ञानेन। तदा समाधानं वदति, बन्धश्चेन्मानसद्वैतं तद्धीरोधेन शाम्यति मानसद्वैतं जीवेन कल्पितः मनोमयः प्रपञ्चः बन्धहेतुश्चेत् सः मनोनिरोधेनैव शाम्यति। यो अत्र मनोनिरोधः स एव योगः खलु? योगः चित्तवृत्तिनिरोधः इत्युच्यते। चित्तवृत्तिनिरोधः योगः, योगश्चित्तवृत्तिनिरोधः योगशास्त्रे इदं प्रसिद्धं वर्तते। अथ योगानुशासनम्, को नाम योगः? योगश्चित्तवृत्तिनिरोधः इत्युच्यते। अतः ज्ञानस्य वैयर्थ्यम् एतावता आशङ्कितं भवति, तस्य समाधानं वक्तव्यं। वैयर्थ्यमस्तु वा बाह्यं न वारयितुमीश्महे प्रयोजनमपेक्षन्ते न मानानीतिः स्थितिः। अस्य व्याख्यानं तु कृतं, बन्धश्चेन् मानसद्वैतं तस्यापि व्याख्यानं जातम्। इदानीं ज्ञानस्य सार्थक्यं वक्तव्यं। कथं वदति? योगेन
द्वैतोपशमः तात्कालिकः उच्यते आत्यन्तिको वा इति विकल्प्य सत्यं योगः बन्धं निवर्तयति किन्तु सा निवृत्तिः कीदृशी वर्तते तात्कालिकी उत आत्यन्तिकी यथा योगी चित्तवृत्तिनिरोधेन मनोमयं प्रपञ्चं निवर्तयति मनोमयं द्वैतं निवृत्तम् इयं द्वैतनिवृत्तिः या योगेन सिद्ध्यति इयं तात्कालिकी भवता अभिमता वा उत आत्यन्तिकी द्वैतोपशमः तात्कालिकः उच्यते उत आत्यन्तिकः तात्कालिकः द्वैतशमस्तु भवति इति मयापि अङ्गीक्रियते यतः यावत्पर्यन्तं सः योगी समाधिदशायां तिष्ठति तद्वैतं नैव भासते अतः तावत्पर्यन्तम् अवश्यमेव तत्र दुःखस्य निवृत्तिर्भवति इति अङ्गीक्रियते तात्कालिकद्वैतशान्तावत्यागानि च निश्चयः ब्रह्मज्ञानं विना न स्यात् इति वेदान्तविदः तत्र सार्थक्यं वदति योगेन यः द्वैतोपशमः न जातः सः तात्कालिक आत्यन्तिकस्तु द्वैतोपशमः योगेन निषिध्यति यतः यदा योगी समाधिदशां सम्प्राप्य पुनर्वित्थानदशाम् आगतः तदा सर्वं द्वैतं भासते एव पुनर्योगं सः करोतु न पुनः व्युत्थानं भवति एवञ्च यावत्पर्यन्तं योगी समाधिदशायां तिष्ठति तावत्पर्यन्तं द्वैतं न भासते अन्यत्र तु भासत एव तर्हि आत्यन्तिकी निवृत्तिः कथं स्यात् द्वैतस्य उपशमः आत्यन्तिकः कथं स्यात् इति चेत् तात्कालिकद्वैतशान्तापि आगामिजनिक्षयः ब्रह्मज्ञानं विना न स्यात् तात्कालिकं द्वैतं निवर्तते सत्यं किन्तु नाम तात्कालिकतया द्वैतस्य निवृत्तिः भवति किन्तु एतावता अग्रे पुनर्दुःखं भवति यावज्जीवं योगः क्रियताम् यदि ज्ञानं नोत्पन्नं तर्हि ज्ञानविहीने सर्वमनेन मुक्तिर्न भवति जन्मशतेन नान्यः पन्था विद्यते येनाय ज्ञानादेव तु कैवल्यम् इत्यादिश्रुत्युत्तरीत्या ज्ञानं विना आत्यन्तिकदुःखनिवृत्तिर्न भवति तस्मात् अस्य जन्मनः नाशे जातेति पुनः जन्मान्तरं भवत्येव तत्र च अवश्यं सुखं दुःखं वा अनुभवति एवञ्च यदा यदा जन्म प्राप्नोति अवश्यं दुःखमनुभवति तर्हि शाश्वती दुःखनिवृत्तिः नैव भवति ज्ञानं विना अयमेव अर्थः वेदान्तेषु आगामिजनिक्षयः ब्रह्मज्ञानं विना न स्यादिति वेदान्तव्यक्ति तत्र अनेकाः श्रुतयः उदाहरणं ज्ञात्वा देवं मुच्यते सर्वपाशैः इति श्वेताश्रुतरोपनिषत् देवं ज्ञात्वा सर्वपाशैः उच्यते देवः आत्मा आत्मज्ञानेन सर्वपाशैः अविद्याकामकर्मभिः मुक्तो भवति एवमेव अन्या श्रुतिः ज्ञात्वा शिवं शान्तिमत्यन्तमिति शिवम् आत्मानं परमात्मानं ज्ञात्वा शान्तिम् अत्यन्तमिति आत्यन्तिक दुःखनिवृत्तिः तस्य भवति तत्रैव श्वेताश्वतरोपनिषदि अन्याश्वतिः यदा चर्मवदाकाशं वेष्टयिष्यन्ति मानवाः तदा देवमविज्ञाय दुःखस्यान्तोपविश्यति एवं काव्यभाषया उच्यते देवम् अविज्ञाय परमात्मज्ञानं विना दुःखस्य अन्तो नैव भविष्यति तथा इति उच्यते ज्ञानं विनापि आत्मज्ञानं विनापि दुःखस्य अन्तो भविष्यति इति उच्यते तर्हि तत् कदा सम्भवेत् यथा चर्म अस्माकं वेष्टनम् आवरणं करोति देहस्य तद्वदेव यदि चर्मवद् वयम् आकाशेन वेष्टनं कुर्मः आकाशस्य वेष्टनं तु नैव भवति चर्मवत् तथापि यदि चर्मवत् आकाशेन वेष्टनं कुर्मः तदा तर्हि आत्मज्ञानं विनापि मोक्षसम्भवति अर्थात्
यथा चर्मण इव आकाशस्य वेष्टनम् अशक्यं तद्वदेव ज्ञानं विना मोक्षप्राप्तिर्विधिः सम्भवति इत्यादि श्रुतिस्मृतिषु अन्वयं व्यतिरेकाभ्यां ब्रह्मज्ञानादेव बन्धनिवृत्तिर्विधीयते। कथम् अत्र अन्वयव्यतिरेको भवतः ज्ञानसत्त्वे द्वैतनिवृत्तिः ज्ञानाभावे द्वैतनिवृत्तेरभावः इति अयमेव अर्थः श्रुतिना। अग्रे ननु बाह्यद्वैतनिवारणम् अन्तरेण अद्वितीयब्रह्मज्ञानमेव नोदीयात् इत्याशङ्क्य तन्निवारण अभावे तस्य मिथ्यात्वज्ञानादेव पारमार्थिकम् अद्वैतं बोद्धुं शक्यत इत्याह अनिवृत्तेति इति। एवं शङ्का बाह्यद्वैतनिवारणम् अन्तरेण अद्वितीयब्रह्मज्ञानमेव नोदीयात् ब्रह्मज्ञानमेव ब्रह्मज्ञाने सत्येव द्वैतनिवृत्तिः इति इदानीम् उक्तम्। किन्तु तत् ब्रह्मज्ञानं कथम् उदेति? यतः ब्रह्मज्ञानं नाम किम्? अद्वितीयब्रह्मज्ञानं वेदान्तप्रतिपाद्यं ब्रह्म सर्वदा अद्वितीयमेव। अतः ब्रह्म ब्रह्म इति केवलं पदम् उच्यते चेदपि तत्र विवक्षितः अर्थस्तु अद्वितीयं ब्रह्म। एवं सति ब्रह्मणः अद्वितीयत्वं कदा भवति? द्वितीयस्य वस्तुनः अभावः। द्वितीयं वस्तु वर्तते चेत् ब्रह्मण अद्वितीयं किन्तु सद्वितीयं भवति, तथा च तदा अद्वितीयब्रह्मज्ञानाभावात् द्वैतस्य निवृत्तिर्भवति। अयं तु अन्योन्याश्रयः, यतः द्वैतनिवृत्तिं प्रति ज्ञानं कारणम् अद्वितीयब्रह्मज्ञानम्, द्वैतनिवृत्तिं प्रति अद्वितीयब्रह्मज्ञानकारणम्, अद्वितीयब्रह्म च द्वैताभावे सिद्ध्यते। अतः बाह्यद्वैतनिवारणम् अन्तरेण ज्ञा अद्वितीयब्रह्मज्ञान ब्रह्मज्ञानमेव नोदीया ब्रह्मज्ञानमेव उत्पद्यते। एवञ्च परमज्ञानाभावे बाह्यद्वैतं तथैव तिष्ठति। बाह्यद्वैताभावे न ब्रह्म अद्वितीयब्रह्मज्ञानोत्पत्ति, अद्वितीयब्रह्मज्ञानोत्पत्तेर्भावे न बाह्यद्वैतनिवृत्ति इति आशङ्क्य वदति तन्निवारण अभावे सत्यं बाह्यं वस्तु अवश्यं निवर्तेत इत्याग्रहो नास्ति। न हि विद्यमानं वयम् अविद्यमानं कर्तुं शक्नुमः। बाह्यं वस्तु अस्ति भाति चेत् तद् भाति नाम, किन्तु तत्र अस्माभिः किं ज्ञातव्यम्? इदं वस्तु किमर्थं भासते? आत्मभिन्नं यदिदं जगत् किमर्थमस्ति इति चेत् एतत् न सत्यम्। कुतः? तत्र श्रुत्या वा युक्त्या वा वादः स्पष्टं ज्ञातुं शक्यते। नेति नेति इत्यादि श्रुतयः, एवमेव यद्यद् ब्रह्मभिन्नं तत्सर्वं मिथ्या इति अस्माकं व्याप्तिः। एवं सति अद्वितीयब्रह्मापेक्षया अन्यदस्ति चेदपि तन्मिथ्या अस्ति। यथा शुक्तौ रजतम् अस्ति इति वयं वदामः, प्रतिभासकाले शुक्तौ रजतम् उत्पन्नम् अस्ति, किन्तु तत् कीदृशं रजतं? प्रातिभासिकं रजतम्। प्रातिभासिकस्य रजतस्य सत्ता अस्माभिरङ्गीक्रियते। यथा वा रज्जौ सर्पः दृष्टः, तत्र पारमार्थिकः सर्पः नास्ति, यतः रज्जुरेव वर्तते इति ज्ञातम्। तथापि यदि सा रज्जुः सर्परूपेण भासेत, यदि एकवारम् इयं रज्जुरेव न सर्पः इति ज्ञानं जातं, तर्हि इतः परं तस्मात् सर्पात् भयं न जायते। यतः सत्यभूतः सर्पः तत्र अस्ति चेत् तस्मात् भयं स्यात्, किन्तु सः प्रतीयमानः सर्पः मिथ्या, तर्हि मिथ्याभूतः अयं सर्पः कथं दंशनं करोति?
एवञ्च दृश्यमानोऽपि सः सर्पः अर्थात् सर्पत्वेन दृश्यमानोऽपि पदार्थः यस्मात् मिथ्या इति ज्ञातं तस्मात् तत्र भयं न जायते। एवमेव द्वैतं वस्तु ब्रह्मभिन्नम् अस्ति भाति तथापि तावता बन्धः नोत्पद्यते कुतः तन्मिथ्या इति ज्ञातम् एवञ्च यन्मिथ्यात्वेन निश्चितं तत् सुखं दुःखं वा न जनयति तथा सर्पस्य विषयं यावत् मिथ्याभूतं चेत् अवश्यं सुखं दुःखं वा न जनयति यथा वा शुक्तौ रजतं दृष्टं तदानीम् इदं रजतमिति ज्ञानं जातं नेदं रजतमिति बाधोऽपि जातः तर्हि बाधः जातश्चेत् पश्चात् पुनरेव रजतरूपेण भासते चेदपि पूर्वं निषेधः जातः खलु नेदं रजतमिति तदानीं केवलं रजतत्वेन प्रतीयते चेदपि तत् आदातुं प्रवृत्तिः न जायते यतः इदं रजतं मिथ्या इति ज्ञातम् एवं द्वैतं वस्तु ब्रह्मभिन्नं भासते चेदपि तद् मिथ्या इति निश्चितं चेत् सुखं दुःखं वा तत् न जनयति। ननु बाह्यद्वैतनिवारणम् अन्तरेण अद्वितीयब्रह्मज्ञानमेव नोदीयात् इत्याशङ्क्य तन्निवारण अभाव अभावेपि तस्य मिथ्यात्वज्ञानादेव पारमार्थिकम् अद्वैतं बोद्धुं शक्यते। अनिवृत्ते पीशसृष्टे श्लोकः अनिवृत्ते पीशसृष्टे द्वैते तस्य मृषात्मतां बुद्ध्वा ब्रह्माद्वयं बोद्धुं शक्यं वस्त्वैक्यवादिनः इति वर्तते। अर्थः इदानीम् उक्त एव तत्स्फुटीकरोमि पुनः अनिवृत्तेऽपि ईशसृष्टे द्वैते ईशसृष्टे द्वैते अनिवृत्ते अपि ईशसृष्टं द्वैतम् आकाशादि जगत् इदम् अस्ति चेदपि तस्य निवृत्तिः अस्माभिः कर्तुं यद्यपि न शक्यते यथा इदानीं भूतले घटः वर्तते तर्हि दण्डेन वयं घटस्य भङ्गं कृत्वा घटं निवर्तयितुं शक्नुमः यथा वा रोगः आगतश्चेत् निवर्तयितुं शक्नुमः किन्तु ईशसृष्टस्य अस्य प्रपञ्चस्य ईशः ईश्वरः ईश्वरेण सृष्टस्य अस्य प्रपञ्चस्य निवृत्तिः अस्माभिः कर्तुं न शक्यते। अनिवृत्ते ईशसृष्टे द्वैते तस्य मृषात्मतां बुद्ध्वा मृषात्मतां मिथ्यात्वं तस्य मिथ्यात्वं बुद्ध्वा ज्ञात्वा ब्रह्माद्वयं बोद्धुं शक्यं ब्रह्मणः सद्वितीयत्वं कदा प्रसज्यते यदि ब्रह्मापेक्षया पारमार्थिकं किञ्चिदस्ति मिथ्याभूतं यावद्वा भवतु तावता सद्वितीयत्वं न प्रसज्यते। ब्रह्म द्वैतस्य मृषात्मतां भूत्वा अद्वयं ब्रह्म बोद्धुं शक्यम् ब्रह्म अद्वयमेव यतः ब्रह्म भिन्नतया भासमानं यत्किञ्चित् तद् मिथ्या इति निश्चितम् बुद्ध्वा मृषात्मतां बुद्ध्वा अद्वयं ब्रह्म बोद्धुं शक्यं वस्त्वैक्यवादिनः वस्तु एकमेव इति यः वदति सिद्धान्ति तस्य इदम् अवश्यमेव वक्तुं शक्यते यत् ब्रह्म अद्वयमेव कुतः अत्र ब्रह्म अद्वयमिति द्वेधापि साधयितुं शक्यते ब्रह्मभिन्नं वस्तु नास्त्येव निवृत्तम् अथवा ब्रह्मभिन्नतया भासते चेदपि भासमानं तन् मिथ्या इदमेव मिथ्यात्वं वस्तुगत्या यन्न विद्यते किन्तु केवलं भासते तर्हि तन्मिथ्या। यथा शुक्तौ रजतं वस्तुभूतं नास्ति तथापि भासते तर्हि भासमानमपि रजतं यथा मिथ्यैव अत एव रजतम् आदातुं प्रवृत्तिः न जायते यथा वा सर्पः रज्जौ सर्पः भासमानोऽपि सः सर्पः मिथ्या इति निश्चितं चेत् तर्हि पुनः भयं न जायते। तद्वदिहापि
ब्रह्मभिन्नस्य मिथ्यात्वनिष्ठये सति ईशसृष्टस्य ब्रह्मभिन्नस्य सत्त्वेति बन्धो न जायते। अग्रे न द्वैतं सात्वज्ञानम् अद्वैतज्ञानप्रयोजकम् अपि तु तन्निवारणमेव इत्यधि निवेशमानं प्रत्याह प्रलये इत्यादि। प्रलये तन्निवृत्तौ तु गुरुशास्त्राद्यभावतः विरोधिद्वैताभावेऽपि न शक्यं बोद्धुमद्वयम्। अत्र श्लोकसङ्ख्या भवति एकचत्वारिंशत्। भवतां केऽपि प्रश्नाः सन्ति चेत् समाधाय अग्रे गच्छामः। किं महोदय महोदय सप्तत्रिंशत् इति उच्चैः वदतु। सप्तत्रिंशत् इति श्लोकस्य अस्य श्लोकस्य अर्थः एकवारं वदतु पुनः। ध्वनिः सप्तत्रिंशत् इति श्लोकस्य अस्य श्लोकस्य अर्थः एकवारं वदतु। सप्तत्रिंशत् पूर्वं वैयर्थ्यमस्तु इति वैयर्थ्यम् आमां वैयर्थ्यमस्तु वा बाह्यं न वारयितुम् ईष्महे। वैयर्थ्यमस्तु इति एकवारं स्थगनीयं। बाह्यस्य पदार्थस्य वैयर्थ्यम् अस्तु न वयं वारयितुम् ईष्महे। तत्र एकवारं स्थगनं कर्तव्यम् इति खलु उक्तं। कुत्र स्थगनीयं? वैयर्थ्यमस्तु बाह्यार्थस्य वैयर्थ्यम् अस्तु। वैयर्थ्यं नाम बाह्यार्थः व्यर्थो भवतु, निष्प्रयोजनं भवतु। अनन्तरं तत्र बाह्यं न वारयितुम् ईष्महे, वयं बाह्यं वारयितुं न ईष्महे इत्यन्वय। वयं बाह्यं वस्तु वारयितुं निवारयितुं निराकर्तुं न शक्नुमः ईष्महे। ईष्महे इत्युक्तौ वयं न शक्नुमः। उत्तमपुरुष बहुवचनम्। वयं न कुर्मः, वयं न शक्नुमः इत्यस्मिन् अर्थे। अग्रे प्रयोजनमपेक्षन्ते नमानानि इति हि स्थितिः। प्रमाणानि प्रयोजनं न अपेक्षन्ते। अस्य कुर्तः पूर्वं विवृतः, संक्षिप्य उच्यते। किञ्चित् वस्तु अस्ति इत्यत्र प्रमाणं वर्तते चेत् अवश्यं स्वीकर्तव्यं। प्रमाणेन तत् सिद्धं चेत् तस्य प्रयोजनम् अस्ति उत न इति तु तस्य वस्तुनः बाधकं न भवति। इदानीं बाह्यः अर्थः प्रमाणसिद्धः। चक्षुरादिना बाह्यमर्थं पश्यामः, निराकर्तुं न शक्नुमः। तस्य प्रयोजनं किम्? प्रयोजनं यद्वा भवतु, प्रयोजनं मा भूदपि, किन्तु प्रमाणानि कथं प्रवर्तन्ते इति चेत् प्रयोजनं यस्य वस्तुनः नास्ति तद्विषयकमपि ज्ञानं जनयन्ति प्रमाणानि। यस्य वस्तुनः प्रयोजनं वर्तते तद्विषयकमेव ज्ञानं भवेदिति नियमो न। यस्य वस्तुनः ज्ञानेन प्रयोजनं नास्ति, यद्वस्तु निरर्थकं, तदपि प्रमाणेन ज्ञातुं शक्नुमः। प्रमाणं तद्विषयकमपि ज्ञानं जनयति। स्फुटं वा? आम्। अग्रे कस्यापि प्रश्नः नास्ति वा महोदय? हा, अष्टत्रिंशत् अस्य श्लोकस्य अर्थः? हा, बन्धश्चेन् मानसद्वैतम्। तस्य अयमर्थः, बन्धश्चेन् मानसद्वैतं तद्धीरोधेन शाम्यति।
मानसद्वैतं बन्धश्चेत्। मानसं वस्तु बन्धः इत्युक्तौ बन्धकारणम् इत्यर्थः। मानसं वस्तु एव यदि बन्धकारणं तर्हि मनोनिग्रहे सति मानसं वस्तु निवर्तते। मनसः प्रवृत्त्या मनोमयः पदार्थः उत्पन्नः। मनसः निग्रहे सति मनोमयः पदार्थोऽपि निवर्तते। स एव योगः, यः मनसः निग्रहः स एव योगः। तेन तद्धीरोधेन शाम्यति, अर्थात् मानसवस्तुविषयकं ये ज्ञानं धीः तस्य रोधेन निरोधेन मानसं वस्तु शाम्यति। तद्यसे योगमेव अतः, अतः यः मानसद्वैतं निवर्तयितुम् इच्छति सः योगमेव अभ्यसेत्। ब्रह्मज्ञानेन किं वद, अत्र ब्रह्मज्ञानस्य किं प्रयोजनम् इति आक्षेपः। ज्ञानस्य वैयर्थ्यम् आशङ्कते। महोदय, एकत्रिंशत् श्लोके या शङ्का कृता सा संख्या मया सम्यक् न बुद्धम्। सत्येवं विषयौ द्वौ स्तः इति खलु? आम् महोदय। सत्येवं विषयौ द्वौ स्तः इति तत्र व्याख्याने एवं शङ्का कृता, धनु मृण्मयघटस्य इव मनोमयघटस्य तेनैव मनसा गृहीतुम् अशक्यत्वात् ग्राहकान्तर अभावाच्च असिद्धिरेव इत्याशङ्क्य। शङ्का एवं वर्तते, मृण्मयः घटः अस्ति इति कथं ज्ञातुं शक्यते? भूतले घटः वर्तते, कथं ज्ञातं? यतः तत्र घटाकारा मनोवृत्तिर्जाता, घटाकारा मनोवृत्तिर्जाता तेन सह घटः अस्ति इति ज्ञातम्। एवञ्च मृण्मयस्य बाह्यस्य घटस्य साधकं वर्तते मनः, मनसा गृह्यते। अर्थात् मनः चक्षुरादिद्वारा घटदेशं गच्छति, तेन घटज्ञानं जातम्। किन्तु यः मनोमयः घटः सः बहिर्नास्ति, सः मनसः परिणामरूपः। यः मनसः परिणामः सः स्वयं मनसा न गृह्यते। मनः अन्यत् किञ्चित् बाह्यं वस्तु गृह्णाति, स्वस्यैव परिणामं स्वयमेव न गृह्णाति। यथा अन्यस्य दाहकस्सन्नपि अग्निः स्वात्मानमेव न दहति, वह्निः वह्निमेव न दहति, काष्ठं दहति। तद्वत् मनोमयं मनसः परिणामं मन एव न जानाति स्वस्य परिणामत्वात्। अतः मनसः परिणामं ज्ञातुम् अन्यद् यत्किञ्चित् अपेक्षते तत् किमपि नास्ति खलु। अतः मनोमयस्य असिद्धिः, स्वस्य ग्रहणं न भवति चेत् तद्वस्तु अस्ति इति न साधयितुं न शक्यते। मृण्मयः घटः अस्ति कुतः? मनसा ज्ञायते। मनसः परिणामभूतः घटः मनोमयः मनसा न गृह्यते, अन्यस्तु नास्ति, तर्हि सुतरा अगृहीतं भवति इति शङ्का। समाधानं किमुच्यते? मृण्मयो मानमेयस्य साक्षिभाष्यस्तु धीमयः। तदा उच्यते धीमयः मनोमयः घटः साक्षिभाष्यः। मनः तद्वृत्तयश्च साक्षिणा गृह्यन्ते। साक्षी तु न विषयाकारेण कदापि न परिणमति, यतः कूटस्थचैतन्यरूपः साक्षि। कूटस्थ इति पदमेव वदति तस्य विकारो नास्ति, परिणामो नास्ति। अतः परिणाम अभावे, परिणाम अभावे अपि कूटस्थः साक्षी विषयं जानाति, केवलं जानाति, विकारं प्राप्नोति इत्यर्थो न, केवलं सः तद्वस्तुस्वरूपं प्रकाशयति।
यथा आलोकः घटं प्रकाशयति चेत् तेन घटप्रकाशनेन आलोके स्वयं न कोऽपि विकारः उत्पन्नः आलोकः तथैव अस्ति तद्वत् यत्किञ्चित् वस्तुस्वरूपं साक्षी प्रकाशयतु नाम तावता सः साक्षी तथैव परिणामरहितः तथैव तिष्ठति एवञ्च मनोमयस्य घटस्य घटस्य वा यस्य कस्यचन पदार्थस्य ग्राहकः भवति साक्षी अस्तु अद्य स्थापयामः पुनः श्वः प्रश्नान् पृच्छन्तु अस्तु महोदय वदतु समापयतु नमः श्रीशङ्करानन्द गुरुपादाम्बुजन्मने सविलासमहामोह ग्राह ग्रासैककर्मणे ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु नमो नमः महोदय नमो नमः महोदय सा